श्रीवल्लभं त्वं सदैव श्रीनृतास्मान्पायिदेवादिदेव भावग्रायं प्रेष् हारिष्णकीर्ते घोरात् प्रष्टाद्धृरास्मा नमस्ते वर्णो माता त्वं पिता तु दीपस्वं दाताययोगक्षेमस्रुतद्गुरुस्वम् ं सर्वस्वं नो प्रभो विश्वमूर्ते होरात्तस्ता दृधरास्मानमस्ते पापं तापं व्याधिमादि च दैन्यं भीतिं क्लेशं त्वं हरासुत्वदैन्यं रातार्नो वीक्षास्य ज्योते भोरातस्ता दृधरास्मानमस्ते ना ्राता नापि दाता न वर्ता शरणो कर्ता शरणोर्ता पूर्वानुग्रहं पुनराते घोरात् कष्टात् दुर्धरास्मा नमस्ते धर्मे प्रीतिं सम्मतिं देहभक्तिं सत्सङ्गापि भुक्तिं च मुक्तिं भाव शक्तिं चाखिलानन्दमूर्ति घोराकष्टाद्विधरास्मानमस्ते लोकपञ्चकमेतद्यो लोकमङ्गलं वर्णनं प्रभटे नियो भक्ता श्रीदत्तते अवधूतचिन्तन श्रीगुरुदेवदत्त